संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठों में हमने जान लिया कि जब रोचते का प्रयोग किया जाता है तब चतुर्थी विभक्ति का प्रयोग होता है। इस पाठ में भी हम चतुर्थी विभक्ति के बारे में और जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां स्वागतम्। पूर्वतन पाठे वयं ज्ञातवन्तः यत् रोचते इति क्रियापदस्य प्रयोगं कुर्मः चेत् पूर्वं चतुर्थी विभक्तिः प्रयोक्तव्या इति। यथा मह्यं फलं रोचते, सैनिकाय युद्धं रोचते, मम पुत्र्यै निद्रा रोचते। इदानीं पुनः स्मरणार्थं तादृशानि कानिचित् वाक्यानि भवन्तः वदन्ति वा? अस्तु, वदामः। भवान् वदतु। उत्तम छात्रेभ्यः पाठनं रोचते। समीचीनम्। अस्माकं राष्ट्रपतिं सर्वेभ्यः रोचते। अस्माकं राष्ट्रपतिः सर्वेभ्यः रोचते। अस्माकं राष्ट्रपतिः सर्वेभ्यः रोचते। रामाय आम्रफलं रोचते। समीचीनम्। भवती वदतु। मह्यं प्रवासः रोचते। प्रवासः रोचते। उत्तमम्। जनेभ्यः उत्तमः नायकः रोचते। अस्मभ्यं संस्कृतं रोचते। बहु समीचीनं। भवती वदतु। महिलाभ्यः आभरणं रोचते। बहु समीचीनं। रोचते प्रयोगे चतुर्थी विभक्तिः भवति इति भवन्तः सम्यक् ज्ञातवन्तः। इदानीं वयम् अन्यानपि कांश्चित् सन्दर्भान् जानीमः यत्र चतुर्थी विभक्तेः प्रयोगः भवति। भगवान् श्रीरामः अस्ति। अहं रामाय नमः इति वदामि। कृष्णः अस्ति। अहं कृष्णाय नमः इति वदामि। शिवभक्ताः सन्ति। शिवभक्ताः किम् इति वदन्ति? इति वदन्ति। बहु समीचीनं। शिवभक्ताः शिवाय नमः इति वदन्ति। एवं यत्र नमः इत्यस्य प्रयोगः भवति तत्र पूर्वं चतुर्थी विभक्तिः भवति। रामाय नमः, कृष्णाय नमः, गोविन्दाय नमः, सरस्वत्यै नमः, लक्ष्म्यै नमः इत्यादि वाक्यानि भवन्ति। इदानीम् एतद्विषये वयम् एकम् अभ्यासं कुर्मः। अत्र केषाञ्चित् देवानां चित्राणि सन्ति। अहम् एकम् एकं चित्रं दर्शयामि। देवस्य नाम अपि वदामि। भवन्तः देवाय नमः इति वदन्तु। सम्यक् नमः वदन्तु, अभिनयमपि कुर्वन्तु। यथा कृष्णः कृष्णाय नमः एवं भवन्तः वदन्तु। वदन्ति वा? अस्तु। कृष्णः कृष्णाय नमः, गणेशः गणेशाय नमः, नारायणः नारायणाय नमः, शिवः शिवाय नमः, आञ्जनेयः आञ्जनेयाय नमः, सुब्रह्मण्यः सुब्रह्मण्याय नमः,
दुर्गा दुर्गायै नमः लक्ष्मीः लक्ष्म्यै नमः इदानीम् एतद्विषये एकम् अभ्यासं कुर्मः। भवतां मध्ये एकः उत्तिष्ठतु, एकस्य देवस्य नाम वदतु। वयं सर्वे तदा तस्मै देवाय नमः इति वदामः। अनन्तरम् अस्मिन् गणे एकं नाम वदतु, सर्वेपि पुनः नमः इति वदामः। भवान् उत्तिष्ठतु, एकं नाम देवस्य नाम वदतु। रामः रामः। रामाय नमः वदन्तु सर्वे। रामाय नमः भवती वदतु। शारदा शारदा। शारदायै नमः कृष्णः कृष्णाय नमः विष्णुः विष्णवे नमः विष्णवे नमः। उत्तमम्। नीलकण्ठः नीलकण्ठाय नमः सरस्वती सरस्वत्यै नमः सूर्यः सूर्याय नमः गौरी गौर्यै नमः गिरीशः गिरीशाय नमः पार्वती पार्वत्यै नमः शिवः शिवाय नमः कुबेरः कुबेराय नमः जगदीशः जगदीशाय नमः बुद्धः बुद्धाय नमः नरसिंहः नरसिंहाय नमः गंगा गंगायै नमः सुब्रह्मण्यः सुब्रह्मण्याय नमः गणेशः गणेशाय नमः अस्माकं संस्कृतौ बहवः देवाः सन्ति। वयं वदामः 33 कोटिदेवाः सन्ति इति। अतः संस्कृते तादृशाः बहवः श्लोकाः सन्ति यत्र देवाय नमः, देव्यै नमः, कृष्णाय नमः इत्यादि प्रयोगाः श्रूयन्ते। वयम् इदानीं तादृशान् कांश्चित् श्लोकान् शृणुमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। गोविन्दाय नमो नमः। वयम् इदानीं यं श्लोकं श्रुतवन्तः तस्मिन् श्लोके चतुर्थी विभक्ति सहितानि रूपाणि कानि कानि सन्ति इति जानीमः। वदन्तु भवन्तः। अत्र चतुर्थी विभक्ति रूपाणि कानि कानि सन्ति? कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय। एतावन्ति चतुर्थी विभक्ति रूपाणि सन्ति। किमर्थम्? अग्रे नमः इत्यस्य प्रयोगः अस्ति। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। सीतायाः पतये
पतये नमः। पश्यन्तु अस्मिन्नपि श्लोके कथं चतुर्थी विभक्ति सहितानि रूपाणि सन्ति। रामाय, रामभद्राय, रामचन्द्राय वेधसे, रघुनाथाय, नाथाय, सीतायाः पतये। एवं चतुर्थी विभक्ति सहितानि बहूनि रूपाणि अस्मिन्नपि पद्ये सन्ति। शिव पंचाक्षरी स्तोत्रं तदपि बहु प्रसिद्धं, नागेन्द्रहाराय त्रिलोचनाय, तत्रापि चतुर्थी विभक्ति सहित रूपाणि सन्ति। तद् पद्यं वयम् इदानीं शृणुमः। नागेन्द्रहाराय त्रिलोचनाय, भस्माङ्गरागाय महेश्वराय, नित्याय शुद्धाय दिगम्बराय, तस्मै नकाराय नमः शिवाय। मन्दाकिनी सलिलचन्दनचर्चिताय, नन्दीश्वर प्रमथनाथ महेश्वराय, मन्दार पुष्प बहुपुष्प सुपूजिताय, तस्मै मकाराय नमः शिवाय। शिवाय गौरी वदनाब्जवृन्द, सूर्याय दक्षाध्वरनाशकाय, श्रीनीलकण्ठाय वृषध्वजाय, तस्मै शिकाराय नमः शिवाय। वसिष्ठकुम्भोद्भव गौतमार्य, मुनीन्द्रदेवार्चितशेखराय, चन्द्रार्कवैश्वानरलोचनाय, तस्मै वकाराय नमः शिवाय। यक्षस्वरूपाय जटाधराय, पिनाकहस्ताय सनातनाय, दिव्याय देवाय दिगम्बराय, तस्मै यकाराय नमः शिवाय। पञ्चाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ, शिवलोकमवाप्नोति, शिवेन सह मोदते। अस्मिन् श्लोके पश्यन्तु, नागेन्द्रहाराय, त्रिलोचनाय, भस्माङ्गरागाय, महेश्वराय, नित्याय, शुद्धाय, दिगंबराय, शिवाय नमः। एवमेव सर्वेषु अपि श्लोकेषु नमः इत्यस्य प्रयोगः अस्ति। अतः पूर्वं चतुर्थी विभक्ति सहितानि रूपाणि सन्ति। अतः नमः इत्यस्य प्रयोगे पूर्वं चतुर्थी विभक्तिः भवति इति वयं सम्यक् जानीमः। बहुवचने अपि देवेभ्यः नमः, सुरेभ्यः नमः इत्यादीनि रूपाणि भवन्ति। अन्यम् एकं सन्दर्भम् इदानीं जानीमः। स्वस्ति इति एकम् अव्ययम् अस्ति। एतस्य प्रयोगं यदा कुर्मः तदानीमपि चतुर्थी विभक्तिः भवति। यथा रामाय स्वस्ति, शुभं भवतु इत्यर्थः। प्रजाभ्यः स्वस्ति, एवं प्रयोगः भवति। स्वस्ति इत्यस्य प्रयोगे पूर्वं चतुर्थी विभक्तिः भवति। इदानीं भवन्तः अपि यस्य कस्यापि नाम उक्त्वा स्वस्ति वदन्ति वा? यथा गिरीशाय स्वस्ति, सहनायै स्वस्ति, एवं वदन्ति वा? भवती वदतु। नित्यायै स्वस्ति, सुष्मायै स्वस्ति, अर्जुनाय स्वस्ति, मित्रेभ्यः स्वस्ति,
अनुषायै स्वस्ति नीरजायै स्वस्ति समीचीनम् युष्मभ्यं स्वस्ति मल्लिकायै स्वस्ति श्वेतायै स्वस्ति सुहासाय स्वस्ति अस्मभ्यं स्वस्ति सर्वेभ्यः स्वस्ति गणेशाय स्वस्ति सुधीन्द्राय स्वस्ति शाश्वताय स्वस्ति आदित्याय स्वस्ति राजीवाय स्वस्ति रमेशाय स्वस्ति श्रीकांताय स्वस्ति बहु समीचीनं सर्वेभ्यः स्वस्ति अन्यानि अपि कानिचित् क्रियापदानि सन्ति येषां प्रयोगे चतुर्थी विभक्तिः उपयोक्तव्या भवति यथा कुप्यति क्रुध्यति कुप्यति क्रुध्यति भीमः दुर्योधनाय कुप्यति रामः रावणाय कुप्यति सुरेशः शंकराय क्रुध्यति कुप्यति अथवा क्रुध्यति एतयोः क्रियापदयोः प्रयोगं यदा कुर्मः तदानीमपि यस्मै कुप्यति तस्य चतुर्थी विभक्तिः भवति ज्ञातम् इदानीम् एतादृश वाक्यानि वदन्ति वा कः कस्मै कुप्यति इति चित्राणि वाक्यानि वदन्तु मिथिला कस्यै अपि न क्रुध्यति ओ कस्यै अपि न क्रुध्यति बहु समीचीनं भवती वदतु अध्यापकः छात्राय कुप्यति कंसः कृष्णाय क्रुध्यति द्रोणः एकलव्याय क्रुध्यति अर्जुनः शंकराय कुप्यति सुनीलः सुरेशाय कुप्यति कर्णः रमेशाय कुप्यति इदानीम् एतद्विषये वयम् एकम् अभ्यासं कुर्मः अत्र केषाञ्चित् नामानि सन्ति कः कस्मै कुप्यति एतद् दृष्ट्वा वक्तव्यं यथा मोहनः विजयाय कुप्यति वदन्तु विजयाय कुप्यति विजयः मनोजाय कुप्यति मनोजः संजीवाय कुप्यति संजीवः मुकेशाय कुप्यति मुकेशः राजेशाय कुप्यति राजेशः मोहनाय कुप्यति समीचीनम् इदानीं क्रुध्यति इति क्रियापदस्य उपयोगं कृत्वा पुनः वाक्यानि वक्तव्यानि वदन्तु मोहनः विजयाय क्रुध्यति विजयः मनोजाय क्रुध्यति मनोजः संजीवाय क्रुध्यति संजीवः मुकेशाय क्रुध्यति मुकेशः राजेशाय क्रुध्यति राजेशः मोहनाय क्रुध्यति एवमपि वक्तुं शक्यते यथा मोहनः विजयाय कुप्यति मोहनः संजीवाय न कुप्यति इदानीं तादृशवाक्यानि वदन्तु अहं शब्दद्वयं दर्शयामि अनन्तरं वदन्तु वदन्तु मोहनः मनोजाय न कुप्यति
एवमेव क्रुध्यति इत्यस्यापि उपयोगः कर्तुं शक्यते। कुप्यति क्रुध्यति क्रियापदयोः प्रयोगे चतुर्थी विभक्तिः भवति इति भवन्तः ज्ञातवन्तः। इदानीम् एतयोः उपयोगं कृत्वा कानिचित् वाक्यानि वक्तव्यानि। भवान् आरम्भं करोतु। लक्ष्मणः रामाय न कुप्यति। उत्तमं। कुप्यति न कुप्यति, क्रुध्यति न क्रुध्यति, सर्वं वक्तुं शक्यते। रामः रावणाय क्रुध्यति। उत्तमम्। सीता लतायै कृप्यति। कुप्यति। कुप्यति। पुनः आरम्भतः। सीता लतायै कुप्यति। उत्तमम्। दुर्योधनः घटोत्कचाय कुप्यति। कृष्णः अर्जुनाय न कुप्यति। सुरेशः रमेशाय कुप्यति। माता मह्यं कुप्यति। सुधन्वा सुहासाय न कुप्यति। मम स्नेहितः मह्यमेव कुप्यति। ओहो उत्तमम्। विक्रमः मह्यं कुप्यति। शिवः पार्वत्यै न कुप्यति। रमा मह्यं कुप्यति। बालिका अकिंचनाय न क्रुध्यति। उत्तमम्। शिक्षकः छात्रेभ्यः कुप्यति। वैद्यः रोगिणे न कुप्यति। पिता पुत्र्यै कुप्यति। पुत्र्यै कुप्यति। उत्तमम्। चन्द्रः सूर्याय न कुप्यति। अभिमन्युः कौरवेभ्यः क्रुध्यति। राजा सेवकाय कुप्यति। वयम् इदानीम् एकं सुभाषितं शृणुमः। वयमिह परितुष्टा वल्कलैः त्वं दुकूलैः समयिह परितोषो निर्विशेषो विशेषः स तु भवति दरिद्रो यस्य तृष्णा विशाला मनसि च परितुष्टे कोऽर्थवान् को दरिद्रः मनसि च परितुष्टे कोऽर्थवान् को दरिद्रः वयमिह परितुष्टा वल्कलैः त्वं दुकूलैः समयिह परितोषो निर्विशेषो विशेषः स तु भवति दरिद्रो यस्य तृष्णा विशाला स तु भवति दरिद्रो यस्य तृष्णा विशाला मनसि च परितुष्टे कोऽर्थवान् को दरिद्रः मनसि च परितुष्टे कोऽर्थवान् को दरिद्रः। सुभाषितस्य अर्थः एवम् अस्ति। कश्चन विरक्तः तापसः कञ्चित् धनिकं दृष्ट्वा एवं वदन्नस्ति। वयमिह परितुष्टाः वल्कलैः त्वं दुकूलैः। वयं वल्कलवस्त्रं धृत्वा तावता एव सन्तुष्टाः स्मः, परन्तु भवन्तः कौशेयवस्त्रं धृत्वा सन्तुष्टाः सन्ति। भवन्तः अपि सन्तुष्टाः, वयमपि सन्तुष्टाः। अत्र आवयोः सन्तोषः समानः अस्ति। अनयोः मध्ये विशेषः कोऽपि नास्ति इत्येव विशेषः। अनन्तरं तापसः वदति, वस्तुतः दरिद्रः नाम कः? सः भवति दरिद्रः यस्य तृष्णा विशाला, यस्य मनसि अत्यधिका आशा अस्ति, सः वस्तुतः दरिद्रः। यदि तादृशी आशा नास्ति तर्हि सः जनः धनिकः एव। अन्ते सुभाषितकारः एकम् उत्तमं सिद्धान्तं वदति, मनसि च परितुष्टे कोऽर्थवान् को दरिद्रः। यदि मनः सन्तुष्टं भवति तर्हि कः दरिद्रः कः धनिकः? मनः यदि सन्तुष्टं भवति तर्हि सर्वेपि समानाः एव इति।
अतः एव मनः एव सर्व सुखस्य दुःखस्य च मूलम। इस सुभाषित का अर्थ, किसी मुनि ने राजा से कहा, हम यहां वल्कल यानी वृक्ष की छाल से संतुष्ट हैं और तुम रेशमी वस्त्रों से संतुष्ट हो। इस प्रकार हम दोनों का संतोष समान है, यहां विशेष भेद नहीं है। जिस व्यक्ति की तृष्णा विशाल होती है वही दरिद्र होता है। मन के संतुष्ट होने पर कौन धनवान और कौन दरिद्र। धन्यवादः। नमो नमः। Thank you.